अथ अनंत व्रत कथा। सूत उवाच अरण्ये वर्तमानास्ते पांडवाः दुःखकर्षिताः कृष्णं दृष्ट्वा महात्मानं पाणिपत्येदम् अब्रुवन्। युधिष्ठिरुवाच कृष्ण आख्याहि भगवन् व्रतं यद्विश्वदुर्लभं यस्याचरणमात्रेण ईप्सितं लभते नरः। कृष्ण उवाच अनन्तव्रतमाहात्म्यं सर्वपापप्रणाशनं सर्वकामप्रदं नृणां स्त्रीणां चैव विशेषतः। शुक्लपक्षे चतुर्दश्यां मासि भाद्रपदे भवेत् तस्याचरणमात्रेण सर्वपापैः प्रमुच्यते। युधिष्ठिरुवाच कृष्ण कोऽयं त्वयाख्यातो यो अनन्ति विश्रुतः किं शेषनाग आहोस्विद् अनन्तः तक्षकः स्मृतः परमात्माथ वानन्त उताहो ब्रह्म उच्यते। एष को अनंत संज्ञो वै तच्छम्ये ब्रूहि केशव। कृष्ण उवाच अनंत इत्यहं पार्थ मम रूपं निबोधय। आदित्यादिषु वारेषु यः कालम् उपपद्यते कलाकाष्ठा मुहूर्तादि दिनरात्रि शरीरवान् पक्षो मासः ऋतुवर्षादि युगकल्प व्यवस्थया योऽयं कालो मया ख्यातः सो अनन्त इति कीर्तितः। सोऽहं कालोऽवतीर्णोऽत्र भुवो भारावतारणात् दानवानां विनाशाय वसुदेवकुलोद्भवः। अनन्तं विद्धि मां पार्थ कृष्णं विष्णुं हरिं शिवं ब्रह्माणं भास्करं सोमं सर्वव्यापिनमीश्वरं विश्वरूपं महाकायं सृष्टिसंहारकारकं। प्रत्ययार्थं मया पार्थ तव रूपं प्रदर्शितं पूर्वमेव महाबाहो योगिध्येयम् अनुत्तमम्। विश्वरूपम् अनन्तं च यस्मिन् इन्द्राश्चतुर्दश वसवो द्वादशादित्याः रुद्राः एकादशानिलाः सप्तर्षयः समुद्राश्च पर्वताः सरितोद्रुमाः नक्षत्राणि दिशो भूमिः पातालं भूर्भुवस्तथा मा कुरुष्वात्र सन्देहं सोऽहं पार्थ न संशयः। युधिष्ठिरुवाच अनन्तव्रतमाहात्म्यं विधिं ब्रूहि जनार्दन किं पुण्यं किं फलं चास्य विधानं चास्य कीदृशं केन चादौ पुराचीर्णं मर्त्ये केन प्रकाशितम् एतत् सर्वं प्रयत्नेन विस्तार्य वद मे प्रभो। श्रीकृष्ण उवाच आसीत् पुरा कृतयुगे सुमन्तुरनाम वै द्विजः वसिष्ठगोत्रे चोत्पन्नः स्वरूपाञ्च भृगोः सुताम् दीक्षा नाम्नी चोपयेमे गृह्योक्तविधिना नृप। तस्याः कालेन सञ्जाता दुहिता शुभलक्षणा शीलानां सुशीला सा वर्धते पितृवेश्मनि। माता तस्यास्तु काले ज्वरदाहेन पीडिता विननाश नदीतीरे मृता स्वर्गपुरं ययौ। सुमन्तुश्च ततोऽन्यां वै धर्मपुत्रसुतां पुनः उपयेमे विधानेन कर्कशां नाम नामतः। दुःशीलां कर्कशां चण्डीं नित्यं कलहकारिणीं सापि शीला पितुर्गेः गृहार्चनरता बभो। कुड्यस्तम्भगृहद्वारे देहलीतोरणादिभिः वर्णकैश्चित्रम् अकरोन्नीलपीतसितासितैः स्वस्तिकैः शङ्खपद्मैश्च अर्चयन्ती दिने दिने। ततः काले बहुतिथे कौमारव्रतवर्तिनी पित्रा दृष्टा तदा तेन स्त्रीचिह्ने यौवने स्थिता। कस्मै देया मया शीला विचार्यैवं सुदुःखितः। एतस्मिन्नेव काले तु कन्यार्थी द्विजपुङ्गवः सुमन्तोश्च गृहं प्राप्तः कौण्डिल्यो गतकल्मषः। सुमन्तुश्च सुशीलां वै कौण्डिल्याय ददौ तदा गृह्योक्तविधिना विवाहम् अकरोत् तदा।
निवर्त्योद्बाहिकं कर्म प्रोक्तवान् कर्कशां प्रति किंचित् धनादिकं देयं जामातुः परितोषकं तच्छ्रुत्वा कर्कशा क्रुद्धा प्रोत्क्षिप्य गृहमण्डनं पेट्टालकं दृढं बद्ध्वा प्रययौ पितृवेश्मनि भोज्यावशिष्टचूर्णेन पाथेयं दत्तवान् द्विजः कौण्डिल्योऽपि विवाह्यैनां पथि गच्छन् शनैः शनैः शीलां सुशीलाम् आदाय नवोढां गोरथेन च मध्याह्ने भोज्यवेलायां समुत्तीर्य सरित्तटे ददर्शशीला स्त्रीणां च समूहं रक्तवाससां चतुर्दश्यां वर्चयन्तं भक्त्या देवं पृथक् पृथक् उपगम्य शनैः शीला पप्रच्छ स्त्रीकदम्बकम् आर्याः किमेतन्मे ब्रूत किन्नां व्रतमीदृशं तावूचुर्योषितः सर्वाः शीलां शीलविभूषणाम् अनन्तव्रतमेतद्धि व्रते अनन्तस्तु पूज्यते सा ब्रवीत् अहमपि एतत् करिष्ये व्रतमुत्तमम् विधानं कीदृशं चास्य किन्दानं कस्य पूजनं स्त्रियः ऊचुः शुक्लपक्षे चतुर्दश्यां मासि भाद्रपदे शुभे कृत्वा दर्भमयं देवं सर्वालङ्कारभूषितं पूपं कृत्वा घृतेनैव भक्तियुक्तेन चेतसा अर्धं विप्राय दातव्यं चार्धं भुञ्जीत वै स्वयं शक्त्या च दक्षिणां दद्यात् वित्तसाक्ष्यं न कारयेत् कर्तव्यं तु सरित्तीरे कथां श्रुत्वा हरेरिमां ध्यात्वानन्तं समभ्यर्च्य मण्डले धूपदीपकैः पुष्पमाल्यैः सुगन्धैश्च नैवेद्यैः पीतवस्त्रकैः सुरेशं देवदेवेशं पीतवस्त्रं चतुर्भुजं तस्याग्रतो दृढं सूत्रं कुङ्कुमारक्तदुग्धोरकं चतुर्दश ग्रन्थिसंयुक्तं स्त्रीभामे करे न्यसेत् पुमांश्च दक्षिणे चैव बहुसौख्यप्रदायकं मन्त्रेणानेन राजेन्द्र यावद् वर्ष समाप्यते अनंत संसार महासमुद्रे मग्नान् समभ्युद्धर वासुदेव अनंत रूपे विनियोजयस्व अनंत रूपाय नमो नमस्ते अनेन डोरकं बद्ध्वा भोक्तव्यं स्वस्थमानसैः ध्यात्वा नारायणं देवम् अनन्तं विश्वरूपिणम् भुक्त्वा चान्ते व्रजेद् गेहं व्रतं प्रोक्तम् इदं तव यो अनन्तस्य व्रतं कुर्यात् वर्षाणि नवपञ्च च सर्वान् कामान् अवाप्नोति विष्णुलोकं च गच्छति। श्रीकृष्ण उवाच एवम् आकर्ण्य राजेन्द्र प्रहृष्टेनान्तरात्मना सापि शीला व्रतं चक्रे करे बद्ध्वा सुदूरकम् पाथे शेषं विप्राय दत्त्वा भुक्त्वा तथैव च पुनर्जगाम सा हृष्टा गोरथेन स्वमाश्रमम् भ्रात्रा सहैव सा शीला राजमाना समन्दिरे तेनानन्तप्रभावेण बभौ गोधनसङ्कुलं गृहाश्रमं श्रेयायुक्तं धनधान्यसमाकुलम् आकुलं व्याकुलं चैव सर्वदा अतिथिपूजनैः सापि माणिक्य काञ्चीभिर्मुक्ताहारविभूषिता दिव्यवस्त्रैश्च सञ्छन्ना सावित्री प्रतिमाभवत् कदाचिदुपविष्टेन भर्त्रा दृष्टः सुदूरकः किमर्थं डोरको बद्धः इत्यपृच्छद्विद्योत्तमः शीलोवाच व्रतं कृतं मया नाथ बद्धो अनन्तस्य डोरकः श्रीमदान्धेन विप्रेण संक्षिप्तं त्रोटितं वृषा को अनन्तिति मूढेन ब्रुवता तेन पापिना क्षिप्तं ज्वालाकुले वह्नौ हाहा कृत्वा प्रधावती शीला गृहीत्वा तत्सूत्रं क्षीरमध्ये समाक्षिपत् तेन कर्मविपाकेन लक्ष्मीस्तस्य क्षयं गता गोधनं तस्करैर्नीतं गृहं चापि प्रदीपितं यद्यथैवागता लक्ष्मीस्तत्तथैव गता पुनः स्वजनैः कलहो नित्यं बन्धनं तर्जनं ततः अनन्ताक्षेपदोषेण दारिद्र्यं पतितं गृहे न किंश्चित् वदति लोकस्तेन सार्धं नराधिप शरीरेणादिसन्तप्तो मनसापि च दुःखितः निर्वेदं परं प्राप्तः
कौण्डिल्यः प्राहतां प्रियां शीले किमे तदुत्पन्नं सहसा शोककारणं येनाति दुःखम् अस्माकं जातः सर्वधनक्षयः स्वजनैः कलहो गेहे न कश्चिन्मां प्रभासते शरीरे तीव्रसन्तापः खेदश्चेतसि दारुणः ईदृशी दुर्गतिः किं कृत्वा सुकृतं भवेत्। प्रत्युवाच ततः शीला सुशीला स्वामिनं प्रति शीलोवाच प्रायो अनन्तकृताक्षेपात् पापसंभवजं फलं भविष्यति महाभागे तदर्थं यत्नमाचर। तच्छ्रुत्वा स च कौण्डिल्यो जगामो गहनं वनं विधिवत्कृतसङ्कल्पो वायुभुक्तजितेन्द्रियः मनसा ध्यायतेऽनन्तं क्वचिद् रक्ष्यामि केशवम् यस्य चाक्षेपदोषेण सञ्जातं मम निर्धनं धनादिकं मम गतं दुःखव्याधि समागमम् एवं संचिन्तयत् सोऽथ बिभ्रामो विजने वने। तत्रापश्यन् महावृक्षं पुष्पितं फलितं तथा वर्जितं पक्षिसङ्घातैः कीटकैरभिभक्षितं समपृच्छद्विजोऽनन्तः क्वचिद्दृष्टो महाद्रुमः ब्रूहि सौम्यं ममातीव दुःखं चेतसि वर्तते। तेनोक्तस्तूतवृक्षेण नानन्तं वेद्म्यहं द्विज एवं विनिष्कृतस्तेन गां ददर्श सवत्सकां तृणमध्ये प्रधावन्तीम् इतश्चेतश्च पाण्डव सोऽब्रवीद्धेनुके ब्रूहि यदि अनन्तस्त्वयेक्षितः गौरुवाचाथ कौण्डिल्यं नानन्तो वीक्षितो मया ततो व्रजन् ददर्शाग्रे वृषभं शाद्वले स्थितम् दृष्ट्वा पप्रच्छ गोस्वामिन् अनन्तो वीक्षितस्त्वया वृषभस्तमुवाचेदं नानन्तो वीक्षितो मया ततो व्रजन् ददर्शाग्रे रम्यं पुष्करिणीद्वयम् अन्योन्य जलकल्लोलैर्वीची कमलशोभितं छन्नं कमलकिञ्जलकैः कुमुदोत्पलमण्डितं सेवितं भ्रमरैर्हंसैश्चक्रवाकोपशोभितं समपृच्छद्विजोऽनन्तो भवतीभ्यां प्रलक्षितः ऊचतुः पुष्करिण्यौ ते नावाभ्यां वोपलक्षितः। ततो व्रजन् ददर्शाग्रे नदीतीरे स्वस्थितं दह्यमानं दिवारात्रौ कच्छपं स्थूलविक्रमम् समपृच्छद्विजोऽनन्तः कच्छपालोकितस्त्वया ततो ब्रवीत् कच्छपः तं नानन्तं वेद्म्यहं द्विज। ततो व्रजन् ददर्शाग्रे वने तिष्ठति उष्ट्रकं तमपृच्छद्विजोऽनन्तः क्वचिद्दृष्टस्त्वयोष्ट्रक। ततो ब्रवीत् उष्ट्रकस्तं नानन्तो वीक्षितो मया ततो व्रजन् ददर्शाग्रे गर्दभं कुञ्जरं तथा तावपि उक्तो मुनीन्द्रेण चिन्ता व्याकुलचेतसा नावाभ्यां वीक्षितोऽनन्तः ताभ्याम् उक्तो द्विजस्तदा। तस्मिन् वने च कौण्डिल्यो विषादम् अगमत्परं दीर्घकालं च निःश्वस्य पपात भुवि विह्वलः नूनं त्यजाम्यहं प्राणान् इति सङ्कल्प्य चेतसे तस्मिन् क्षीणे सुनिर्वीर्णे कौण्डिल्ये ब्राह्मणोत्तमे कृपया अनन्तदेवोऽपि प्रत्यक्षं समजायत। वृद्धब्राह्मणरूपेण इति एहि इति उवाच तं नास्ति गम्यस्त्वया विप्र समुद्रो विस्तरोऽग्रतः अहमपि आगतस्तस्माद् अनन्तो नैव दृश्यते। एवं श्रुत्वा ततो वाक्यं सहसा स तपोनिधिः वह्निं प्रज्वालितः शीघ्रं मरणाय समुद्यतः। वृद्धब्राह्मण उवाच क्वचिद् द्विजवरानन्तः त्वया दग्धः किमग्निना इत्युक्त्वा दर्शयामास शङ्खचक्रगदाधरं स दृष्ट्वा तादृशं रूपम् अनन्तम् अपराजितं पापोऽहं पापकर्माहं पापात्मा पापसंभवः त्राहि मां पुण्डरीकाक्ष सर्वपापहरो भव। अद्य मे सफलं जन्म जीवितं सफलं तथा यदृष्टोऽसि मया देव करुणा दीनवत्सलः। तच्छ्रुत्वा अनन्तदेवोऽपि दत्त्वा तस्मै वरत्रयं दारिद्र्यनाशनं धर्म्यं विष्णुलोकं तथाक्षयं प्रतिगृह्य द्विजोऽप्याह भगवन्तम् अधोक्षजम्। कौण्डिल्योवाच को वृक्षः का च गौः सर्पः
किं तत् पुष्करिणीद्वयं खरश्च कुञ्जरश्चैव देव मे ब्रूहि तत्त्वतः। अनंत उवाच सचूतवृक्षो विप्रोऽसौ विद्वान् वै वेदगर्वितः विद्या न दत्ता शिष्येभ्यः तेनासौ तरुतां गतः। यस्त्वया वृषभो दृष्टो लोभार्थी कृषको भवत् सा च गौर्भ्रमते ज्ञेया ब्राह्मणी बीजहारिणी। निस्वादं जलमस्यैव तेन पापेन दूषिता शतसर्पो महाकायः सर्वशास्त्रविशारदः। ब्रह्मस्वे रमते नित्यं पापात्मा क्रूरविग्रहः धर्माधर्मव्यवस्थानं तच्च पुष्करिणीद्वयं खरः क्रोधस्त्वया दृष्टः कुञ्जरो धर्मनिन्दकः अशास्त्रः कुप्रतिग्राही ग्राहकः पुरुषो भवेत्। उष्ट्रो दृष्टो वने रम्ये तेन पापेन क्रन्दते कच्छपो यस्त्वया दृष्टो नदीतीरे व्यवस्थितः दूषितं ब्राह्मणं शास्त्रं तेन पापेन दह्यते। ब्राह्मणं माम अनंतं हि गुह्यं संसारसागरे इत्युक्तं च मया सर्व विप्र गच्छ पुनर्गृहं कुरु तत्र व्रतं चेदं नववर्षाणि पञ्च च ततः तुष्टः प्रदास्यामि अक्षयस्थानमुत्तमम्। यहापि विविधान् भोगान् भुक्त्वा चापि मनोरथान् पुत्रैः पौत्रैः परिवृतः ततो मोक्षम् अवाप्स्यसि इति दत्त्वा वरं देवः तत्रैवान्तर्धीयत कौण्डिल्योऽपि गतो गेहं सकारानन्तकव्रतं प्रवेशयित्वा स्वगृहं गृहीत्वा शुभदूरकं स्वां पुरीं दर्शयामास दिव्यनारीनरैर्युतां तस्यां प्रविश्य स्वात्मानं दिव्यसिंहासने सुहे शीलया सह धर्मात्मा भुक्त्वा भोगान् यथेप्सितान् अन्ते जगाम स्वर्गं तु नक्षत्रं चाभवत् पुनः तत्रैव च समुद्भूतः प्रज्वलन् दृश्यतेऽम्बरे अनेन व्रतधर्मेण सम्यक् चीर्णेन पाण्डव। एतत्ते कथितं राजन् व्रतानां व्रतमुत्तमं कीर्तिः आयुः यशो भूमिः श्रीः अनन्तप्रसादतः यत्कथाश्रवणेनापि पठनेन नरोत्तमाः सर्वपापविनिर्मुक्ताः यास्यन्ति परमां गतिम्। संसारसागरगुहासु सुखं विहर्तुं वाञ्छन्ति ये कुरुकुलोद्भवशुद्धसत्त्वाः सम्पूज्य च त्रिभुवनेशम् अनन्तरूपं बध्नन्ति दक्षिणकरे शुभडोरकन्ते। श्रीभविष्यपुराणोक्त श्रीमद् अनन्तव्रतकथा समाप्ता।